ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। शांकर भाष्यम अध्याय दूसरा, श्लोक क्रमांक 22। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। वासांसि वस्त्राणि जीर्णानि दुर्बलतां गतानि यथा लोके विहाय परित्यज्य नवानि अभिनवानि गृह्णाति उपादत्ते नरः पुरुषः अपराणि अन्यानि तथा तद्वद् एव शरीराणि विहाय जीर्णानि अन्यानि संयाति संगच्छति नवानि देहि। आत्मा पुरुषवत् अविक्रियः एव इत्यर्थः। कस्मात् अविक्रियः एव इति आह। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः। एवं प्रकृतं देहिनं न छिन्दन्ति शस्त्राणि निरवयवत्वात् न अवयवविभागं कुर्वन्ति। शस्त्राणि अस्यादीनि तथा न एनं दहति पावकः अग्निः अपि न भस्मीकरोति तथा न च एनं क्लेदयन्ति आपः। अपां हि सावयवस्य वस्तुनः आर्द्रीभावकरणेन अवयवविश्लेषापादने सामर्थ्यम् तत् न निरवयवे आत्मनि संभवति। तथा स्नेहवत् द्रव्यं स्नेहशोषणेन नाशयति वायुः एनं तु आत्मानं न शोषयति मारुतः अपि। यतः एव तस्मात् अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः। यस्मात् अन्योन्यनाशहेतुभूतानि एनम् आत्मानं नाशयितुं नोत्सहन्ते। अस्यादिनि तस्मात् नित्यः नित्यत्वात् सर्वगतः सर्वगतत्वात् स्थाणुः इव स्थिरः इति एतत्। स्थिरत्वात् अचलः अयम् आत्मा अतः सनातनः चिरन्तनः न कारणात् कुतश्चित् निष्पन्नः अभिनवः इत्यर्थः। न एतेषां श्लोकानां पौनरुक्त्यं चोदनीयम् यतः एकेन एव श्लोकेन आत्मनः नित्यत्वम् अविक्रियत्वं च उक्तं न जायते म्रियते वा इत्यादिना। तत्र यत् एव आत्मविषयं किञ्चित् उच्यते तत् एतस्मात् श्लोकार्थात् न अतिरिच्यते। किञ्चित् शब्दतः पुनः उक्तं किञ्चित् अर्थतः इति। दुर्बोधत्वात् आत्मवस्तुनः पुनः पुनः प्रसंगमापाद्य शब्दान्तरेण तदेव वस्तु निरूपयति भगवान् वासुदेवः। कथं नु नाम संसारिणां
असंसारित्व बुद्धिगोचरताम् आपन्नं सत् अव्यक्तं तत्त्वं संसारनिवृत्तये स्यात् इति। किंच अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। सर्वकरण अविषयत्वात् न व्यज्यते इति अव्यक्तः अयम् आत्मा। अतः एव अचिन्त्यः अयम्। यत् हि इन्द्रियगोचरः तत् चिन्ताविषयत्वम् आपद्यते। अयं तु आत्मा अनि अनिन्द्रियगोचरत्वात् अचिन्त्यः। अतः एव अविकार्यः। यथा क्षीरं दध्यातञ्चनादीनां विकारी न तथा अयमात्मा निरवयवत्वाच्च अविक्रियः। न हि निरवयवं किञ्चित् विक्रियात्मकं दृष्टम्। अविक्रियत्वात् अविकार्यः अयम् आत्मा उच्यते। तस्मात् एवं यथोक्तप्रकारेण एनम् आत्मानं विदित्वा त्वं न अनुशोचितुम् अर्हसि। हन्त अहम् येषां मया एते हन्यन्ते इति आत्मनः अनित्यत्वम् अभ्युपगम्य इदम् उच्यते। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैव नैवं शोचितुमर्हसि। अथ च इति अभ्युपगमार्थः। एनं प्रकृतम् आत्मानं नित्यजातं लोकप्रसिद्ध्या प्रत्यनेकशरीरोत्पत्तिः प्रत्यनेकशरीरोत्पत्ति जातः जातः इति मन्यसे। प्रतीतत्तद्विनाशं नित्यं वा मन्यसे मृतं मृतः मृतः इति। तथापि तथा अभावे अपि आत्मनि त्वं महाबाहो न एवं शोचितुम् अर्हसि। जन्मवतः जन्मनाशवतः नाशश्च इति एतावश्यंभाविनां सॉरी नाशश्चेत्येतावश्यंभाविनाविति तथा च सति चातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। जातस्य हि लब्धजन्मनः ध्रुवः अव्यभिचारी मृत्युः मरणं ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्यः अयं जन्ममरणलक्षणः अर्थः। तस्मिन् अपरिहार्ये अर्थे न त्वं शोचितुम् अर्हसि। कार्यकरणसङ्घातात्मकान्यपि भूतानि उद्दिश्य शोकः न युक्तः कर्तुम्। यतः अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। अव्यक्तादीनि अव्यक्तम् अदर्शनम् अनुपलब्धिः आदिः येषां भूतानां पुत्रमित्रादिकार्यकरणसङ्घातात्मकानां तानि अव्यक्तादीनि भूतानि प्राक् उत्पत्तेः उत्पन्नानि च प्राक् मरणात् अव्यक्तमध्यानि।
निन्दातेर्दुःखात् नु किम् तस्मात् one minute, ततः तस्मात् तेर्दुःखात् दुःखतरं नु किम् ततः कष्टतरं दुःखं नास्ति। युद्धे पुनः क्रियमाणे करणादिभिः हतो वा प्राप्स्यसे स्वर्गम् जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय आयकृतनिश्चयः हतः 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 वा प्राप्स्यसि स्वर्गम् हतः सन् स्वर्गं प्राप्स्यसि जित्वा वा कर्णादीन् शूरान् भोक्ष्यसे महिम् उभयथापि तव लाभः एव इत्यभिप्रायः यतः एवं तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः जेष्यामि शत्रून् मारयिष्यामि वा इति निश्चयं कृत्वा इत्यर्थः तत्र युद्धं स्वधर्मम् इति एवं युद्धमानस्य उपदेशम् इमं शृणु सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि सुखदुःखे समे तुल्ये कृत्वा रागद्वेषौ अपि अकृत्वा रागद्वेषौ अपि अकृत्वा इति एतत् तथा लाभालाभौ जयाजयौ च समौ कृत्वा ततः युद्धाय युज्यस्व घटस्व न एवं युद्धं कुर्वन् पापम् अवाप्स्यसि इति एषः उपदेशः प्रासङ्गिकः शोकमोह अपनयनाय लौकिकः न्यायः स्वधर्मम् अपि चावेक्ष्य इति आद्यैः श्लोकैः उक्तं न तु तात्पर्येण परमार्थदर्शनम् इह प्रकृतं तच्च उक्तम् उपसंह्रियते एषा ते विहिता इति शास्त्रविषयविभागप्रदर्शनाय इह हि प्रदर्शिते पुनः शास्त्रविषयविभागे उपरिष्टात् ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् इति निष्ठाद्वयविषयं शास्त्रं सुखं प्रवर्तिष्यते श्रोतारः च विषयविभागेन सुखं ग्रहीष्यन्ति इति अतः आह ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः